प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवा मामकाश्पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीक्यं व्यूढं दुर्योधनस्तदा आचार्यमुखसंगम्य राजावचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढं द्रुपदपुत्रेण समशिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि विनुजानो विराटश्च द्रुपदश्च महारथा पुस्तकेषु चेकिताना काशीराजश्च वीर्यवान् पूरिषु कुन्तिभोजश्च दैव्यश्च नरपुङ्गवान् युधामान्यश्च विक्राणाम् उत्तमोऽध्यायश्च वीर्यवान् सौभाग्यो द्रुपदेयश्च सर्वैः महारथा